श्रीलक्ष्मी रमणं नौमि गौरी रमणरूपिणं स्फोटरूपं यतस्सर्वं जगदेतद् विवर्तते भूषणसारः लकारार्थनिर्णयः अद्यतनतारिका तावत् 26 जून् मासस्य। इदानीम् इतः पूर्वतनकक्ष्यायां यद् एवमपि तत्तत्कालत्वेन तत्तत्कालबोधस्य अनुभवसिद्धान् तदेव किल अनुभवसिद्धानुपपत्तिः इति विभाव्यते। तदास्तु शब्दप्रयोगाधिकरणवृत्तिकालत्वव्याप्यधर्मत्वेन उपलक्षित तत्तत्कालत्वावच्छिन्ने एव लटः शक्तिः इत्येवं पर्यन्तम् उक्तम्। इत्युक्ते गतकक्षायामेव सर्वम् उक्तं। काले एव वर्तमानत्वं स्यात्। इतः पूर्वं तावत् क्रियायामेव वर्तमानत्वं साधितं। क्रियायां वर्तमानत्वम् इत्युक्ते प्रारब्धत्वम् अपरिसमाप्तत्वम् इत्येतदुभयविशिष्टत्वमेव वर्तमानत्वं। तदेव उच्यते प्रारब्धत्वे सति अपरिसमाप्तत्वं नाम प्रारब्धत्वम् अपरिसमाप्तत्वम् इत्येतदुभयं यस्मिन् अधिकरणे विद्यते तत्रैव किं स्यात् वर्तमानत्वं स्यात्। तर्हि तस्मिन् पक्षे क्रिया एव वर्तमानक्रिया इति उच्यते। प्रयोगे तावत् व्यवहारे तावत् कालः एव वर्तमानः इति उच्यते। तर्हि मूले यत् लक्षणम् उक्तं तद् असमीचीनम् इति प्रश्नः कृतः। अतः किं कृतं, काले वर्तमानत्वसाधनाय एकं लक्षणं प्रदर्शितं गतकक्ष्यायां। तदास्तु शब्दप्रयोगाधिकरणवृत्ति शब्दप्रयोगः इत्युक्ते इदानीं मया पचति इति शब्दः प्रयुज्यते। तस्य अधिकरणं तादृशशब्दप्रयोगस्य अधिकरणं किं विद्यते, देशः अपि विद्यते, व्यक्तिः अपि विद्यते, कालः अपि विद्यते। तथापि अत्र कालः विवक्ष्यते अधिकरणत्वेन। स च कालः किं रूपः विद्यते, नववादनरूपः विद्यते। अधिकरणवृत्ति तस्मिन् नववादनरूपे काले किम् अस्ति, कालत्वं विद्यते। तादृशकालत्वव्याप्यधर्मः एवञ्च एतादृशकालत्वेन तत्र कालत्वव्याप्य धर्मः कुत्र अस्ति इत्युक्ते इतरकालेषु नाम अत्र किम् एकनिमेषाधिकनववादनादनन्तरं दशवादनपर्यन्तम् कालाः सन्ति। तेषु अपि काले एते एव कालाः उपलक्षिताः। किमिति उपलक्षिताः, व्याप्यधर्मत्वेन उपलक्षिताः। अवगतं वा, व्याप्यधर्मत्वेन उपलक्षिताः। तादृश उपलक्षित तत्तत्कालावच्छिन्ने तदेव किल कालत्वावच्छिन्ने तत्तत्कालत्वम् इत्युक्ते इदानीं साक्षात् कः भेदः इत्युक्ते नववादनरूपस्य अथवा नववादनात् एकनिमेषाधिकनववादनपर्यन्तकालस्य इतरेषां खण्डकालानां च मध्ये कः भेदः इत्युक्ते साक्षात् पचति इति प्रयोगस्य अधिकरणभूतत्वम् अस्यैव विद्यते। नववादनात् एकनिमेषे इत्येवं भवतु। इतरेषु तावत् पचति इति शब्दप्रयोगाधिकरणत्वं नास्ति। एवं तथापि शब्दप्रयोगाधिकरणत्वेन उपलक्षिताः ते कालाः। अवगतं वा, शब्दप्रयोगाधिकरणवृत्तिकालत्वव्याप्य धर्मवत्वेन उपलक्षिताः सन्ति। किञ्च ते कथं सन्ति, तत्तत्कालावच्छिन्नाः अपि सन्ति, कालत्वावच्छिन्नाः। पश्यतु, एवं पश्यतु। इदानीं वयं किं वदामः, तत्र द्रव्यगुणकर्मसामान्यविशेषसमवाय अभावाः सप्तपदार्थाः इति वदामः। तत्र पदार्थत्वं तावत् किं व्यापकं विद्यते, द्रव्यत्वं तावत् व्याप्यं विद्यते। तर्हि पदार्थत्वव्याप्य द्रव्यत्वावच्छिन्नं किं विद्यते, द्रव्यं विद्यते इति वयं वदामः किल। तथैव वदामः किल। वस्तुतः न्यायशैलीं पूर्णतया अहं न जानामि, किञ्चिदेव जानामि। एवमेव अथवा अन्यथा वदन्ति वा, एवमेव किल। वदतु, किमपि यदि विशेषः कोऽपि विशेषः अस्ति तर्हि। सामान्यतया किं पदार्थत्वं कुत्र विद्यते, सप्तसु अपि पदार्थेषु विद्यते, परन्तु द्रव्यत्वं नाम द्रव्ये एव विद्यते। तद्वत् तत्र द्विनिमेषाधिकनववादने तावत् नववादनरूपे काले द्विनिमेषाधिकनववादनत्वम् एव विद्यते। एवं रीत्या त्रिनिमेषाधिकनववादने
त्रिनिमेषाधिकनववादनत्वमेव विद्यते एवञ्च तत्तत्कालेषु तत्तद्धर्माः एव सन्ति यथा वा द्रव्ये द्रव्यत्वमेव विद्यते गुणे गुणत्वमेव विद्यते क्रियायां क्रियात्वमेव विद्यते परन्तु सर्वत्र किं विद्यते पदार्थत्वं विद्यते एवमेव तत्र द्विनिमेषाधिकनववादनादारभ्य दशवादनपर्यन्तं सर्वेषु अपि कालेषु सर्वेपि कालाः तत्तत्कालत्वावच्छिन्नाः सन्ति तथापि तेषु सर्वेषु व्यापकत्वेन कः धर्मः विद्यते इति पृष्टे पचति इति शब्दप्रयोग अधिकरणवृत्ति कालत्वं सर्वत्र व्याप्तं विद्यते सर्वत्र इत्युक्ते द्विनिमेषाधिकनववादनादारभ्य सर्वत्र व्याप्तं विद्यते तर्हि अयमेव धर्मः व्यापकः कः धर्मः तत्र शब्दप्रयोग अधिकरणवृत्ति कालत्वं विद्यते किल तदेव कालत्वं किं विद्यते व्यापकं विद्यते परन्तु तद्व्याप्यत्वम् इतरेषु वस्तुतः नास्ति किल इति प्रश्नः तत्र द्रव्ये द्रव्यत्वमपि वस्तुतः विद्यते पदार्थत्वमपि विद्यते गुणे गुणत्वमपि विद्यते पदार्थत्वमपि विद्यते परन्तु द्विनिमेषाधिकनववादनादारभ्य दशवादनपर्यन्तं विद्यमानकालेषु शब्दप्रयोग अधिकरणवृत्तिकालत्वं नास्ति किल तर्हि एतद् व्याप्यत्वम् इतरेषु विद्यते इति कथं वा वक्तुं शक्यते इति पृष्टे तथा उपलक्षिताः विद्यमानत्वेन विवक्षिताः उपलक्षिताः अवगतं वा एवं समाधानं वस्तुतः नास्ति एव परन्तु किमर्थम् एवं शास्त्रकाराः वदन्ति इत्युक्ते लोके प्रयोगः विद्यते किल लोके व्यवहारः विद्यते नववादने अयं पचति इति वदति दशवादनपर्यन्तं यः पाकः तं सम्पूर्णं पाकं तां सर्वां पाकक्रियां मनसि निधाय एव नववादने पचति इति वदति वा तर्हि लोकव्यवहारः अस्माभिः तावत् किं साधनीयः तदर्थमेव उपायः अन्यथा शास्त्रकाराणां किम् एवं कथने आग्रहः कः विद्यते இல்லையா சமர்த்தனம் பண்ண வக்கீல் மாதிரி தான் அட்வொகேட்ஸ்லாம் இதாதி சாஸ்திரக்காரெல்லாம் லோக பிரயோகத்தை சமர்த்தனம் பண்ணுறதுக்காக அவ்வளோ சிரமப்பட்டு வந்திருக்காங்க அவகதம் வா சமாப்தம் तदनन्तरं क्रियारम्भात् पूर्वं समाप्त्युत्तरं च अधीते पचति इत्यादि प्रयोगापत्तिः स्यात् इति केक्रान्त यदि एवं विद्यते क्रियारम्भात् पूर्वं किं पचति अधीते अधीते इत्यावत् वर्तमानकालः पचति इत्यपि तदेव स्वीकुर्मः पचति इत्येव स्वीकुर्मः तदा प्रकृत उदाहरणं सोनादा नन्नार्थं नववादने पचति त्वया उच्यते परन्तु दशवादनपर्यन्तं ये खण्डकालाः सन्ति तेषु सर्वेषु अपि कालेषु वस्तुतः शब्दप्रयोग अधिकरणवृत्तिकालत्वं नास्ति तथापि विद्यमानत्वेन भवता उच्यते किल तद्वदेव पूर्वतनकालेषु अपि इत्युक्ते नववादनात् पूर्वं अष्टवादनपर्यन्तं भवतु अथवा कल्पकालपर्यन्तं भवतु सर्वेषु अपि किं स्यात् एतादृशशब्दप्रयोग अधिकरण वृत्ति कालत्व व्याप्य धर्मवत्वेन उपलक्षितत्वम् इतरेषु कालेषु सम्भवति किल तर्हि किं भवति इतः पूर्वं नववादने वदति देवदत्तः पचति इति ततः पूर्वं तावत् अष्टवादनात् नववादनपर्यन्तं यज्ञदत्तः अपचत् यज्ञदत्तनिष्ठ क्रिया अपि पचति इति शब्देन निर्देष्टुं शक्या स्यात् अवगतं वा इति वदति क्रियारम्भात् पूर्वं तद्वदेव समाप्त्युत्तरम् इत्युक्ते दशवादन अनन्तरम् अन्यः पाकः चलति सोऽपि पाकः कीदृशः अस्माभिः उत्तरीत्या नववादने पचति इति यः शब्दः प्रयुक्तः तत्र शब्दप्रयोगाधिकरण वृत्ति कालत्व व्याप्य धर्मत्वेन उपलक्षितत्वं कुत्रापि सम्भवति दशवादनादनन्तरं तत्रापि पचति इत्येव पर्याप्तं स्यात् एवञ्च नववादने यः पचति इति उच्यते शब्दः स एव पर्याप्तः किं तत्र भूतक्रियां तद्वत् भविष्यत्क्रियामपि बोधयितुं स एव लकारः क्रिया पदम् इत्युक्ते लकारः स एव लकारः पर्याप्तः इति स्यात् किल इति आपद्यते इत्यापत्तिः क्रियारम्भात् पूर्वं समाप्त्युत्तरं च
अधीते पचति इत्यादि प्रयोगापत्तिः तर्हि इयं प्रयोगापत्तिः वारणीया आपत्तिः आपत्तिः इत्युक्ते आपत् यथा भवति तद्वत् आपत्तिः भवतु नाम आपत्तिः அது விபத்து ரான்னா வந்தால் பரவாயில்லன்னு சொல்லக்கூடாது प्रयोगापत्तिः इत्युक्ते वारणीया सा आपत्तिः इत्यर्थः अस्तु नाम इति न वक्तव्यं प्रयोगापत्तिस्तु स्ववृत्ति प्रागभाव स्ववृत्ति प्रागभाव अप्रतियोगी वृत्तित्व स्ववृत्ति ध्वंसा प्रतियोगी प्रकृत ध्वंसा प्रकृतियोगी प्रकृत क्रियानुयोगिकत्वाभ्यां विशेषितेन आधेयता संबंधेन अन्वय नियमोपगमेन वारणीया इदानीम् इयम् आपत्तिः वारणीया तदर्थं किं वदति एकम् उपायं वदति आधेयता सम्बन्धेन अन्वय नियम उपगमेन वारणीया इयम् आपत्तिः इत्युक्ते स्ववृत्ति प्रागभाव अप्रतियोगी वृत्तित्व वृत्तित्वेन विशेषितेन आधेयता संबंधेन अन्वय नियमोपगमेन वारणीया सः एकः अपचति इत्यत्र स्ववृत्ति ध्वंस अप्रतियोगी प्रकृत क्रियानुयोगिकत्वाभ्यां विशेषितेन इदा ओन्नडुत्तुको स्ववृत्ति प्रागभाव अप्रतियोगी वृत्तित्व वृत्तित्वेन वच्चिकलामा अप्रतियोगी वृत्तित्वेन विशेषितेन आधेयता संबंधेन अन्वय नियमोपगमेन वारणीया ஒன்று என்ன அப்படி சொல்லி பார்க்கலாம் அது ஃபஸ்ட்டு முதல்ல क्रियारम्भात् पूर्वं किं विद्यते तत्रापि कश्चन कालः विद्यते इदनु क्रियारम्भात् पूर्वम् इत्युक्ते भूतकालः इत्यपि न भूतकालः इत्यपि नैव भवतु मया तावत् इतः पूर्वं कथनवेलायां भूतकालम् आधारीकृत्य मया उक्तं भूतकालः भूतक्रिया अपि मास्तु भूतकालः गृह्यताम् इत्युक्ते नववादनात् पूर्वम् अपि कश्चन कालः विद्यते कल्पकालादारभ्य कालः विद्यते अथवा अष्टवादनादारभ्य कालः विद्यते तस्मिन् तत्कालवाचकत्वमपि कस्य स्यात् पचति इत्यत्र लटः स्यात् तद्वत् समाप्ति अनन्तरमपि यः कालः विद्यते मया तावत् क्रियामादाय उक्तं इतः पूर्वं क्रिया मास्तु यतः क्रियां त्यक्त्वा एव अयम् उपायः आरब्धः अतः क्रियां त्यजतु परन्तु क्रियाम् आदाय एव निर्देशः क्रियते इत्युक्ते नववादने या क्रिया पश्यतु नववादनकालस्य उदाहरणं कदा सम्भवति इत्युक्ते क्रियाम् आदाय एव இல்லையா ஒரு क्रियै நடந்தாதான வந்து नववादने काचन क्रिया प्रचलति तदानीम् अयं पचति इति प्रयुङ्क्ते तदानीं कश्चन कालः क्रिया शब्दप्रयोगः कालः तर्हि क्रियाम् आदाय एव व्यवहारः भवति क्रिया यदि नास्ति तर्हि पचति इति शब्दप्रयोगः नैव सम्भवति अत एव अयं किं वदति कथनवेलायां क्रियारम्भात् पूर्वं समाप्त्युत्तरं च इत्युक्ते क्रियायाः समाप्त्युत्तरं च अधीते पचति इत्यादि प्रयोगापत्तिः इति पूर्वमुक्तं तस्य कथं वारणं स्ववृत्ति प्रागभाव अप्रतियोगी वृत्तित्व विशेषितेन आधेयता संबंधेन अन्वय नियमोपगमेन कथं एतत् स्ववृत्ति इत्यत्र स्वशब्देन कः ग्राह्यः नववादनकालः ग्राह्यः स्ववृत्ति तस्मिन् काले किं स्यात् प्रागभाव अप्रतियोगित्वं स्यात् अप्रतियोगी इत्युक्ते इदानीं नववादनकाले तत्र प्रागभावः कदा इत्युक्ते एकनिमेषो न नववादने 9:55 किं स्यात् नववादनस्य प्रागभावः स्यात् अवगतं वा एवञ्च एवञ्च प्रागभाव अप्रतियोगी प्रागभावस्य
प्रतियोगी कः नववादनकालः तत्र अप्रतियोगित्वं स्यात् कुत्र स्यात् प्रतियोगित्वमेव अस्मिन् स्यात् अप्रतियोगित्वं तावत् इदानीं पश्यतु इदानीम् इतः पूर्वं शब्दप्रयोगाधिकरणवृत्तिकालत्वव्याप्यधर्मः शब्दप्रयोगाधिकरणवृत्तिकालत्वम् इत्येव गृहीतं शब्दप्रयोगाधिकरणवृत्तिकालत्वम् इति गृहीते एव इतरेषु इत्युक्ते द्विनिमेषाधिकनववादनादारभ्य दशवादनपर्यन्तम् एतद् व्याप्यत्वं विद्यते इति साधितं कः प्रश्नः इतः पूर्वमपि एतादृश धर्मव्याप्यत्वं विद्यते अथवा वक्तुं शक्यते उपलक्षितत्वं सम्भवति इति प्रश्ने तदानीं किं वदति स्ववृत्ति इत्यत्र स्वशब्देन कः ग्राह्यः नववादनकालः इत्युक्ते शब्दप्रयोगाधिकरणवृत्तिकालत्वं शब्दप्रयोगाधिकरणवृत्तिकालः ग्राह्यः तत्र किं ग्राह्यम् इत्युक्ते प्रागभाव अप्रतियोगित्वं तत्र प्रागभाव प्रतियोगित्वमेव तदेव परन्तु अत्र प्रागभाव अप्रतियोगित्वं तत्र तर्हि स्वशब्देन किं ततः प्राक् यः कालः प्रागभावे एव प्रागभाव अप्रतियोगित्वं कथं अत्र प्रागभावः इत्यनेन नववादनात् प्राक् यः कालः स एव तत्रैव प्रागभावः तत्र एव अप्रतियोगित्वमपि वर्तते प्रतियोगित्वं तावत् नववादनकालात् आरभ्य प्रतियोगित्वं तत्र अप्रतियोगित्वम् इति उक्तत्वात् ततः प्राक् एव तर्हि वृत्तिशब्दः स्ववृत्ति इति विद्यते स्ववृत्तिः किं प्रागभाववृत्ति प्रागभाव नो तत् प्रागभाव एव प्रागभाव अप्रतियोगित्वं स्यात् वा प्रागभावे तावत् प्रागभाव एवम् अप्रतियोगित्वं तत्रैव प्रागभावप्रतियोगित्वं तावत् इदानीं प्रागभावध्वंसानन्तरं प्रागभावः इति कश्चन पदार्थः ग्राह्यः किल ततः स्वशब्देन कः ग्राह्यः स्ववृत्ति प्रागभावाप्रतियोगी वृत्तित्व स्ववृत्ति प्रागभाववृत्ति अप्रतियोगी प्रागभाववृत्ति इति अस्ति वा स्ववृत्ति प्रागभाव अप्रतियोगी प्रागभावः भवति नववादनात् प्राक् तत् प्रतियोगी भवति नववादनादारभ्य यः कालः तत्र प्रागभावप्रतियोगी इदानीं किम् अस्माकं कार्यं किं कर्तव्यम् इत्युक्ते पूर्वं शब्दप्रयोगाधिकरणवृत्तिकालत्वव्याप्य धर्मत्वेन उपलक्षितेषु कालेषु लटः शक्तिः विद्यते तदेव किल पचति इति प्रयोगः शब्दप्रयोग अधिकरणं किम् इत्युक्ते नववादनं तद्वृत्तिकालत्वं तादृशकालत्व व्याप्य धर्मत्वेन उपलक्षिताः सन्ति अन्ये कालाः तर्हि एवमेव शब्दप्रयोग अधिकरण वृत्ति कालत्व व्याप्य धर्मत्वेन उपलक्षितत्वं क्रियारम्भात् पूर्वं विद्यमानकालेषु अपि सम्भवति दशवादने क्रियासमाप्त्यनन्तरं ये कालाः सन्ति तेषु अपि कालेषु सम्भवति अतः लटः तत्रापि शक्तिः स्यात् इति आपत्तिः वारणीया प्रथमं किम् उच्यते तर्हि एकम् अंशं तत्र निवेशयामः तत्र इदानीं प्रथमं तावत् नववादनात् पूर्वं यः कालः तत्र लटः शक्तिः तत्र किं वर्तमानत्वं तावत् व्यावर्तनीयं तदेव किल तत्र यदि वर्तमानत्वं व्यावर्त्यते तर्हि तत्र लटः शक्तिः न स्यात् लटः वर्तमाने शक्तिः नववादनात् पूर्वं विद्यमानकाले वर्तमानत्वं नास्ति इति वक्तव्यं तदेव किल अस्माकं कर्तव्यं परन्तु इदानीं यत् लक्षणम् उक्तम् इत्युक्ते अनुकूलाय यत् लक्षणं प्रणीतं तल्लक्षणं प्रतिकूले अपि अन्वेति अतः तद् प्रतिकूलम् अथवा अनिष्टे अपि इष्टे अलक्ष्ये सत्यम् इष्टे यत् इष्टसाधनार्थं यत् लक्ष्यं कृतं यत् लक्षणं कृतं तत् अनिष्टे अपि लक्ष्ये तत्
किम् अन्वेति तदेव किल तदर्थं वदति एवं कुर्मः कश्चन कालः यः कालः यः सर्वोऽपि कालः यः कोऽपि कालः शब्दप्रयोग अधिकरणवृत्ति कालत्वव्याप्य धर्मत्वेन यः कोऽपि कालः उपलक्षितः भवतु सः सर्वोऽपि कालः वर्तमानकालः इति मास्तु अन्यः अपि अंशः अपेक्ष्यते कः अंशः स्ववृत्ति प्रागभाव अप्रतियोगी वृत्तित्वेन विशेषितेन आधेयता संबंधेन अन्वयनियमः उपगन्तव्यः स्वीकर्तव्यः इत्युक्ते यस्मिन् काले शब्दप्रयोगाधिकरणवृत्तिकालत्वव्याप्य धर्मत्वं विद्यते धर्मत्वेन उपलक्षितत्वं विद्यते किञ्च सत्कालवृत्तिप्रागभाव अप्रतियोगी वृत्तित्वमपि स्यात् स एव कालः वर्तमानत्वेन विवक्षितव्यः इत्युक्ते इदानीं नववादनात् पूर्वं विद्यते किल कश्चन कालः नववादन एकं कालं अष्टवादनम् इति किञ्चित् स्वीकरोतु तदानीमेव वक्तुं सौकर्यं स्यात् अष्टवादनकाले किं विद्यते नववादने पचति इति शब्दः प्रयुज्यते एवञ्च शब्दप्रयोगाधिकरणवृत्ति कालत्वव्याप्य धर्मवत्वेन उपलक्षितत्वम् अष्टवादने सम्भवति न केवलम् एतत् पर्याप्तम् अपि तु स्ववृत्तिप्रागभावः इत्युक्ते नववादने यः प्रागभावः विद्यते तादृशप्रागभावस्य प्रतियोगी न स्यात् कः कालः पचति इति शब्दः यस्मिन् काले प्रयुज्यते तस्मिन् काले अष्टवादने यः प्रागभावः विद्यते तत् प्रागभावप्रतियोगित्वं नववादने न स्यात् अप्रतियोगित्वं स्यात् तदेव भवतु अहं तावत् प्रतियोगित्वं न स्यात् इति वदामि सः अप्रतियोगित्वं स्यात् इति वदति तावदेव किल भवतु நான் ஒரு மாதிரி எனக்கு இப்படி சொன்னால் சௌகரியம் நான் நினச்சிட்டு இருக்கேன் நீ பரவாயில்ல விஷயம் ஒன்று தான் परन्तु पश्यतु तत्र प्रतियोगित्वं विद्यते भवतु प्रतियोगित्वं किं कारणम् इत्युक्ते नववादने अष्टवादने कस्य प्रागभावः विद्यते नववादनकालस्य प्रागभावः विद्यते तर्हि नववादनरूपे काले अष्टवादनरूपे काले यः प्रागभावः तस्य प्रागभावस्य प्रतियोगित्वम् एव विद्यते एवञ्च अप्रतियोगित्वं स्यात् तादृश अप्रतियोगी वृत्तित्वेन यदि प्रयोगाधिकरणत्वं स्यात् इत्युक्ते यः कालः पचति इति शब्दप्रयोगस्य अधिकरणं विद्यते सः कालः तावत् कीदृशः न स्यात् इति पृष्टे अन्यः यः कालः शब्दप्रयोगाधिकरणवृत्ति कालत्वव्याप्य धर्मत्वेन उपलक्षितः तन्निष्ठ प्रागभाव अप्रतियोगीपि स्यात् अवगतं वा एवं सत्येव सः अष्टवादनकालः किमिति वक्तुं शक्यते वर्तमानः इति वक्तुं शक्यते अवगतं वा इदानीं पङ्क्तिरीत्या पश्यतु स्ववृत्ति अष्टवादनं स्वीकरोति इदानीं तावत् अस्माभिः वर्तमानत्वेन साधनीयः वर्तमानत्वेन पूर्वपक्षिणः वर्तमानत्वेन साधनीयः पूर्वपक्षिणः वर्तमानत्वेन साधनीयः कालः कः अष्टवादनं पूर्वपक्षे आपत्तिकर्ता यः विद्यते तस्य वर्तमानत्वेन विवक्षितः कालः अष्टवादनकालः स्ववृत्ति तादृश अष्टवादनवृत्ति प्रागभाव तत्र कश्चन प्रागभावः तस्य प्रागभावस्य प्रतियोगी कः इत्युक्ते प्रतियोगित्वं कुत्र प्रतियोगिनः बहवः भवेयुः परन्तु इदानीम् अस्माकं तावत् नववादनकालः विवक्ष्यते एवञ्च प्रागभावप्रतियोगी एव नववादनकालः स एव नववादनकालः शब्दप्रयोग अधिकरणं विद्यते यत् शब्दप्रयोगाधिकरणं यः कालः तद्वृत्ति कालत्वं विद्यते किल एवञ्च तस्मिन् अधिकरणे
किं न स्यात् अप्रतियोगित्वं न स्यात् तादृश अप्रतियोगित्ववृत्तित्वेन अपि तादृश अप्रतियोगित्ववृत्तिकालत्व व्याप्य धर्मवत्वेन यः उपलक्षितः कालः स एव वर्तमानकालः तादृशधर्मः कुत्र नास्ति इत्युक्ते अष्टवादने नास्ति भवतु नववादनादारभ्य दशवादनपर्यन्तम् अस्ति वा अस्ति कथम् इत्युक्ते नववादनादनन्तरं पश्यतु तत्र ते सर्वेपि इत्युक्ते नववादनरूपे काले यत् प्रतियोगित्वं विद्यते तादृश प्रतियोगी निरूपित प्रागभाव अधिकरणानि तानि न सम्भवति प्रागभावः इत्युक्ते एव प्रागभावः कस्माश्चित् कालात् पूर्वभावी एव किल उत्तरभावी नास्ति नववादने पचति इति वदति तर्हि तदनन्तरं विद्यमानकालेषु किं न स्यात् एवञ्च स्ववृत्तिप्रागभाव अप्रतियोगिवृत्तित्वं विद्यते पश्यतु तदपि पश्यतु द्विनिमेषाधिक दशवादनपर्यन्तं ये पर्यन्तकालेषु ये अनेके प्रागभावाः सन्ति तत्तत् प्रागभाव प्रतियोगित्वं नास्ति नववादने अप्रतियोगित्वमेव विद्यते एवं तत् अप्रतियोगित्ववृत्ति अप्रतियोगित्व शब्दप्रयोगाधिकरण एतदुभय धर्मविशिष्ट धर्मी वृत्तिकालत्वव्याप्य धर्मवत्वेन उपलक्षितत्वं सर्वेषु अस्ति इति सम्भवति एवं रीत्या भूतक्रियायां वारणं भवति अन्यथा अनन्तरं पश्यामः